గోవింద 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 गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रियवतु। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। सुवर्गाय वै सुवर्गायेति सुवहागाय वै लोकाय लोकाय देवरथः देवरथो युज्यते देवरथ इति देवरथः युज्यते यत्राकूताय मनुष्यरथः यत्राकूतायेति यत्र आकूताय मनुष्यरथ एषः मनुष्यरथ इति मनुष्यरथः एष खलु खलु वै देवरथः देवरथो यत् देवरथ इति देवरथः यदग्निः अग्निरग्निम् अग्निं युनज्मि युनज्मि शवसा शवसा घृतेन घृतेनेति इत्याह आह युनक्ति युनक्त्येव एवैनम् एनगुंसः स एनम् एनं युक्तः युक्तः सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमभिवहति वहति सर्वाभिः पंचभिर्युञ्जात् पंचभिरिति पंचाभिः युञ्जाद्युक्तः युक्तोऽस्य अस्याग्निः अग्निः प्रच्युतः प्रच्युतः स्यात् प्रच्युत इति प्राच्युतः स्यादप्रतिष्ठिताः अप्रतिष्ठिता आहुतयः अप्रतिष्ठिता इत्यप्रतिष्ठिताः आहुतयः स्युः आहुतय इत्याहुतयः स्युरप्रतिष्ठिताः अप्रतिष्ठिता स्तोमाः अप्रतिष्ठिता इत्यप्रतिष्ठिताः स्तोमा अप्रतिष्ठितानि अप्रतिष्ठितान्युक्तानि अप्रतिष्ठितानि इत्यप्रतिष्ठितानि उक्तानि तिसृभिः प्रातः सवने तिसृभिरिति तिसृभिः प्रातः सवनेभिः प्रातः सवन इति प्रातः सवने अभिमृशति मृशति त्रिवृद् त्रिवृद्वै त्रिवृदिति त्रिवृद् वा अग्निः अग्निर्यावान् यावानेव एवाग्निः अग्निस्तं तं युनक्ति युनक्ति यथा यथानसि अनसि युक्ते युक्त आधीयते आधीयत एवम् आधीयत इत्याधीयते एवमेव
एव तत् तत्प्रति प्रत्याहुतयः आहुतयस्तिष्ठन्ति आहुतय इत्याहुतयः तिष्ठन्ति प्रति प्रतिस्तोमाः स्तोमाः प्रति प्रत्युक्थानि उक्थानि यज्ञायज्ञियस्य यज्ञायज्ञियस्य स्तोत्रे स्तोत्रे द्वाभ्यामभि अभिमृशति मृषत्येतावान् एतावान् वै यज्ञः यज्ञो यावानग्निष्टोमः अग्निष्टोमो भूमा अग्निष्टोम इत्यग्निस्तोमः भूमा तु त्वयि वा अस्यातः अत ऊर्ध्वः ऊर्ध्वः क्रियते यावानेव एव यज्ञः यज्ञस्तम् तमन्ततः अन्वारोहति द्वाभ्याम् अन्वारोहतीत्यनु आरोहति द्वाभ्याम् प्रतिष्ठित्या एकया प्रतिष्ठित्या इति प्रतिष्ठित्यै एकया प्रस्तुतम् अप्रस्तुतम् भवति अप्रस्तुतमित्यप्रस्तुतम् भवत्यथा अभिमृशति उपैनम् एनमुत्तरः उत्तरो यज्ञः उत्तर इत्युत्तरः यज्ञो नमत्यथो अथो सन्दत्यै अथो इत्यथो सन्दत्यै सन्दत्या इति सन्दत्यै प्रवै वा एषः लोकाच्यवदेयः अग्निम् चिनुते न वै वा एतस्यानिष्टके अनिष्टक आहुतिरित्याहुतिः कल्पते यां वै वा एषोनिष्टके अनिष्टक आहुतिम् जुहोति आहुतिमित्याहुतिम् जुहोति स्रवति वै सा तागुस्रवन्ती यज्ञः यज्ञो नो अनुपरा भवति यज्ञम् यजमानो पुनश्चितिम् चिनुते पुनश्चितिमिति पुनः चितिम् चिनुत आहुतीनाम् प्रतिष्ठित्यै आहुतीनामित्याहुतीनाम् प्रतिष्ठित्यै प्रतिष्ठित्या इति प्रतिष्ठित्यै प्रत्याहुतयः आहुतयस्तिष्ठन्ति आहुतय इत्याहुतयः तिष्ठन्ति न यज्ञः परा भवति परा भवतीति परा भवति न यजमानोऽष्टौ
उपदधाति दधात्यष्टाक्षरा अष्टाक्षरा गायत्री अष्टाक्षरेत्यष्टा अक्षरा गायत्री गायत्रेण गायत्रेणैव एवैनम् एनम् छन्दसा छन्दसा चिनुते चिनुते यद् यदेकादश एकादश त्रैष्टुभेन त्रैष्टुभेन यद् यद्वादश द्वादश जागतेन जागतेन छन्दोभिः छन्दोभिरेव छन्दोभिरिति छन्दः एवैनम् एनम् चिनुते चिनुते नपात्कः नपात्को वै वै नाम नामैषः एषोऽग्निः अग्निर्यद् यत्पुनश्चिदिः पुनश्चिदिर्यः पुनश्चिदिरिति पुनः चिदिः य एवम् एवं विद्वान् विद्वान् पुनश्चिदिम् पुनश्चिदिम् चिनुते पुनश्चिदिमिति पुनः चिदिम् चिनुत तृतीयात् तृतीयात् पुरुषात् पुरुषादन्नम् अन्नमत्ति अत्ति यथा यथा वै वै पुनराधेयः पुनराधेय एवम् पुनराधेय इति पुनः आधेयः एवम् पुनश्चिदिः पुनश्चिदिर्यः पुनश्चिदिरिति पुनः चिदिः योऽज्ञाधेयेन अज्ञाधेयेन न अज्ञाधेयेनेत्यग्नि आधेयेन नर्ध्वोति रध्वोति सः स पुनराधेयम् पुनराधेयमा पुनराधेयमिति पुनः आधेयम् आधत्ते धत्ते यः योऽग्निम् अग्निम् चित्वा चित्वा नर्ध्नोति रध्नोति सः स पुनश्चिदिम् पुनश्चिदिम् चिनुते पुनश्चिदिमिति पुनः चिदिम् चिनुते यत् यत्पुनश्चिदिम् पुनश्चिदिम् चिनुते पुनश्चिदिमिति पुनः चिदिम् चिनुतर्ध्यै रध्या अथो अथो खलु अथो इत्यथो खल्वाहुः आहुर्ना न चेतव्या चेतव्येति इति रुद्रः रुद्रो वै वा एषः एष यत् यदग्निः अग्निर्यथा यथा व्याघ्रम् व्याघ्रगुं सुप्तम् सुप्तम् बोधयति बोधयति तादृक् तादृगेव एव तत् तदथो अथो खलु अथो इत्यथो खल्वाहुः आहुश्चेतव्या चेतव्येति इति यथा यथा वसीयागुंसम् वसीयागुंसम् भागधेयेन भागधेयेन बोधयति भागधेयेनेति भागाधेयेन बोधयति तादृक् तादृगेव एव तत् तन्मनुः मनुरग्निम् अग्निमचिनुत अचिनुत तेन तेन नार्ध्वोत् आर्ध्वोत्सः स एताम्
एतां पुनश्चितिम् पुनश्चितिमपश्यत् पुनश्चितिमिति पुनः चितिम् अपश्यत्ताम् तामचिनुत अचिनुत तया वै सः स आर्ध्रोद्यत् यत्पुनश्चितिम् पुनश्चितिम् चिनुते पुनश्चितिमिति पुनः चितिम् चिनुत रध्या इत्यर्ध्यै छन्दश्चिदम् चिन्वीत छन्दश्चिदमिति छन्दः चिदम् चिन्वीत पशुकामः पशुकामः पशवः पशुकाम इति पशुकामः पशवो वै छन्दागुंसि छन्दागुंसि पशुमान् पशुमानेव पशुमानिति पशुमान् एव भवति भवति श्येनचितम् श्येनचितम् चिन्वीत श्येनचितमिति श्येनचितम् चिन्वीत सुवर्गकामः सुवर्गकामः श्येनः सुवर्गकाम इति सुवर्गकामः श्येनो वै वयसाम् पतिष्ठः पतिष्ठः श्येनः श्येन एव भूत्वा सुवर्गम् लोकम् सुवर्गमिति सुवर्गम् लोकम् पतति कङ्कचितम् चिन्वीत कङ्कचितमिति कङ्कचितम् चिन्वीत यः कामयेत शीर्षण्वानमुष्मिन् शीर्षण्वानिति शीर्षण्वान् अमुष्मिन् लोके स्यामिति शीर्षण्वानेव शीर्षण्वानिति शीर्षण्वान् एवामुष्मिन् लोके भवति अलजचितम् चिन्वीत अलजचितमित्यलजचितम् चिन्वीत चतुःसीतम् प्रतिष्ठाकामः चतुःसीतमिति चतुःसीतम् प्रतिष्ठाकामश्चतस्रः प्रतिष्ठाकाम इति प्रतिष्ठाकामः चतस्रो दिशः दिक्षुष्वेव प्रतिष्ठति प्रउगचितम् चिन्वीत प्रउगचितमिति प्रउगचितम् चिन्वीत भ्रातृव्यवानिति भ्रातृव्यवान् प्रैव एव भ्रातृव्यान्नुदत उभयतः प्रउगम् चिन्वीत उभयतः प्रउगमित्युभयतः प्रउगम् चिन्वीत यः कामयेत जातान् भ्रातृव्यान् नुदेय जनिष्यमाणानिति प्रैव एव जातान् भ्रातृव्यान् नुदते जनिष्यमाणान् रथचक्रचितम् चिन्वीत रथचक्रचितमिति रथचक्रचितम्
चिन्वीत भ्रातृव्यवान् भ्रातृव्यवान् वज्रः भ्रातृव्यवानिति भ्रातृव्यवान् वज्रो वै रथः रथो वज्रम् वज्रमेव एव भ्रातृव्येभ्यः प्रहरति हरति द्रोणचितम् द्रोणचितम् चिन्वीत द्रोणचितमिति द्रोणचितम् चिन्वीतान्नकामः अन्नकामो द्रोणे अन्नकाम इत्यन्नकामः द्रोणे वै वा अन्नम् ह्रियते सयोनि सयोन्येव सयोनीति सा योनि एवान्नमव अवरुन्धे रुन्धे समूह्यम् चिन्वीत समूह्यमिति समूह्यम् चिन्वीत पशुकामः पशुकामः पशुमान् पशुकाम इति पशुकामः पशुमानेव पशुमानिति पशुमान् एव भवति परिचाय्यम् चिन्वीत परिचाय्यमिति परिचाय्यम् चिन्वीत ग्रामकामः ग्रामकामो ग्रामी ग्रामकाम इति ग्रामकामः ग्राम्येव एव भवति श्मशानचितम् चिन्वीत श्मशानचितमिति श्मशानचितम् चिन्वीत यः कामयेत पितृलोके पितृलोकहृद्ध्युयाम् पितृलोक इति पितृलोके हृद्ध्युयामिति इति पितृलोके पितृलोक एव पितृलोक इति पितृलोके एवर्धोति विश्वामित्रजमदग्नि वसिष्ठेन विश्वामित्रजमदग्नि इति विश्वामित्रजमदग्नि वसिष्ठेन अस्पर्धेता गोंसः स एता जमदग्निर्विहव्या अपश्यत् विहव्या इति विहव्याः अपश्यत्ताः ता उपाधत्ता अधत्तताभिः ताभिर्वै सह स वसिष्ठस्येन्द्रियम् वीर्यमवृङ्क्त यद्विहव्या उपदधाति विहव्या इति विहव्याः उपदधातीन्द्रियम् उपदधातीत्युपदधाति इन्द्रियमेव ताभिर्वीर्यम् यजमानो भ्रातृव्यस्य वृङ्गे होतुर्धिष्णिय उपदधाति यजमानायतनम् वै यजमानायतनमिति यजमानायतनम् वै होता स्व एवास्मै अस्मायतने आयतन इन्द्रियम् आयतन इत्यायतने इन्द्रियम् वीर्यमवरुन्धे उपदधाति दधाति द्वादशाक्षरा
द्वादशाक्षरा जगति द्वादशाक्षरेति द्वादश अक्षरा जगति जागताः जागताः पशवः पशवो जगत्या जगत्यैव एवास्मै अस्मै पशून् वा अवरुन्धे वृन्धेष्टावष्टौ अष्टावष्टावन्येषु अष्टावष्टावित्यष्टौ अष्टौ अन्येषु धिष्णियेषु उपदधाति दधात्यष्टाशभाः अष्टाशभाः पशवः अष्टाशभा इत्यष्टाशभाः पशवः पशूनेव वा अवरुन्धे रुन्धे षड्मार्जालीये षड्वै वा ऋतवः खलु वै देवाः पितर ऋतूनेव एव देवान् पितॄन् प्रीणाति वाजसातय इति वाजसातये इत्यनुष्टुक् अनुष्टुक् प्रतिपद अनुष्टुरित्यनुष्टुक् प्रतिपद्भवति प्रतिपदिति प्रतिपद भवति तिस्रोऽनुष्टुभः अनुष्टुभश्चतस्रः अनुष्टुभ इत्यनुष्टुभः चतस्रो गायत्र्यः गायत्र्यो यत्तिस्रः तिस्रोऽनुष्टुभः अनुष्टुभस्तस्मात् अनुष्टुभ इत्यनुष्टुभः तस्मादश्वः अश्वस्त्रिभिः त्रिभिस्तिष्ठन् त्रिभिः तिष्ठति यच्चतस्रः चतस्रो गायत्र्यः गायत्र्यस्तस्मात् सर्वागश्चतुरः चतुरः पदः प्रतिदधत् पलायते पलायते परमा वै वा एषा छन्दसां यदनुष्टुक् अनुष्टुक् परमः अनुष्टुगित्यनुष्टुक् परमश्चतुष्टोमः चतुष्टोमस्तोमानाम् चतुष्टोम इति चतुःस्तोमः स्तोमानाम् परमस्त्रिरात्रः त्रिरात्रो यज्ञानाम् त्रिरात्र इति त्रिरात्रः यज्ञानाम् परमोऽश्वः अश्वः पशूनाम् परमेणैव एनम् परमताम् गमयत्येकविंशमहः एकविंशमित्येकविंशम् अहर्भवति यस्मिन्नश्वः आलभ्यते 12 आलभ्यत इत्यालभ्यते 12 मासाः पञ्चर्तवः ऋतवस्त्रयः
त्रय इमे लोकाः लोका असौ असावादित्यः आदित्य एकविंशः एकविंश एषः एकविंश इत्येकविंशः एष प्रजापतिः प्रजापतिः प्राजापत्यः प्रजापतिरिति प्रजापतिः प्राजापत्योऽश्वः प्राजापत्य इति प्राजापत्यः अश्वस्तम् तदेव एव साक्षाद्रुध्रोति साक्षादिति साक्षात् रुध्रोति शक्वरयः शक्वरयः पृष्ठम् भवन्ति भवन्त्यन्यदन्यत् अन्यदन्यच्छन्दः अन्यदन्यदित्यन्यत् अन्यत् छन्दोऽन्ये अन्ये वै अन्ये इत्यन्ये अन्ये वा एते पशवः पशव आलभ्यन्ते लभ्यन्त उदेव इव ग्राम्याः ग्राम्या उदेव इवारण्याः आरण्या यच्छक्वरयः शक्वरयः पृष्ठम् भवन्ति भवन्त्यश्वस्य अश्वस्य सर्वत्वाय पार्थुरश्वम् सर्वत्वायेति सर्वत्वाय पार्थुरश्वम् ब्रह्मसामम् पार्थुरश्वमिति पार्थुरश्वम् ब्रह्मसामम् भवति ब्रह्मसाममिति ब्रह्मसामम् भवति रश्मिना वै वा अश्वः अश्वो यतः यत ईश्वरः ईश्वरो वै वा अश्वः अश्वो यतः अयतो प्रतिष्ठितः अप्रतिष्ठितः पराम् अप्रतिष्ठित इत्यप्रतिष्ठितः पराम् परावतम् गन्तो परावतमिति परावतम् गन्तो पार्थुरश्वम् ब्रह्मसामम् पार्थुरश्वमिति पार्थुरश्वम् ब्रह्मसामम् भवति ब्रह्मसाममिति ब्रह्मसामम् भवत्यश्वस्य अश्वस्य यत्यै धृत्यै सङ्कृत्यच्छावाकसामम् सङ्कृतीति सङ्कृति अच्छावाकसामम् भवति अच्छावाकसाममित्यच्छावाकसामम् भवत्युत्सन्नयज्ञः उत्सन्नयज्ञो वै उत्सन्नयज्ञ इत्युत्सन्नयज्ञः वा एषः एष यदश्वमेधः अश्वमेधः कः अश्वमेध इत्यश्वमेधः कस्तद्वेद वेदेति इत्याहुः आहुर्यदि यदि सर्वो वा क्रियते न वा सर्व इति सङ्कृत्यच्छावाकसामम् सङ्कृतीति सङ्कृति अच्छावाकसामम् भवति अच्छावाकसाममित्यच्छावाकसामम् भवत्यश्वस्य अश्वस्य सर्वत्वाय पर्याप्त्यै
सर्वत्वायेति सर्वात्वाय पर्याप्त्या अनन्तरायाय पर्याप्त्या इति परिआप्त्यै अनन्तरायाय सर्वस्तोमः अनन्तरायायेत्यनन्तः आयाय सर्वस्तोमोऽति रात्रः सर्वस्तोम इति सर्वस्तोमः अतिरात्र उत्तमम् अतिरात्र इत्यदि रात्रः उत्तममः उत्तममित्युत्तमम् अहर्भवति भवति सर्वस्य सर्वस्याप्त्यै आप्त्यै सर्वस्य सर्वस्य जित्यै जित्यै सर्वम् सर्वमेव एव तेन तेनाप्नोति आप्नोति सर्वम् सर्वम् जयति जयतीति जयति यदेकेन एकेन सर्गस्थापयति सर्गस्थापयति यज्ञस्य सर्गस्थापयतीति संस्थापयति यज्ञस्य सन्तत्यै सन्तत्या अविच्छेदाय सन्तत्या इति सन्तत्यै अविच्छेदायैन्द्राः अविच्छेदायेत्यविच्छेदाय ऐन्द्राः पशवः पशवो ये ये मुष्कराः मुष्करायत् यदैन्द्राः ऐन्द्राः सन्तः सन्तोऽग्निभ्यः अग्निभ्यः लभ्यन्ते अग्निभ्य इत्यग्निभ्यः आलभ्यन्ते देवताभ्यः आलभ्यन्त इत्यालभ्यन्ते देवताभ्यः समदम् समदम् ददाति समदमिति समदम् ददात्याग्नेयैः आग्नेयैस्तृष्टुभः तृष्टुभो याज्यानुवाक्याः याज्यानुवाक्याः कुर्यात् याज्यानुवाक्या इति याज्यानुवाक्याः कुर्याद्यत् यदाग्नेयैः आग्नेयैस्तेन तेनाग्नेयाः आग्नेया यदृष्टुभः तृष्टुभस्तेन तेनैन्द्राः ऐन्द्राः समृद्ध्यै समृद्ध्यैन समृद्ध्या इति समृद्ध्यै न देवताभ्यः देवताभ्यः समदम् समदम् दधाति समदमिति समदम् दधाति वायवे वायवे नियुत्वते नियुत्वते तु परम् नियुत्वत इति नियुत्वते तु परमा आलभते लभते तेजः तेजोऽग्नेः अग्नेर्वायुः वायुस्तेजसे तेजस एषः एष आलभ्यते लभ्यते तस्मात् तस्मात् यद्रियङ् वायुः वायुर्वाति वाति तद्रियङ् तद्रियङ् अग्निः अग्निर्दहति दहति स्वम् स्वमेव एव तत्तेजः तेजोनु अन्वेति यत् यन्न न नियुत्वते नियुत्वते स्यात् नियुत्वत इति नियुत्वते स्यादुतु उन्माद्येत् माद्येद्यजमानः यजमानो नियुत्वते नियुत्वते भवति नियुत्वत इति नियुत्वते
भवति यजमानस्यानुन्मादाय अनुन्मादाय वायुमती अनुन्मादायेत्यनुदुर्मादाय वायुमती श्वेतवती वायुमती इति वायुमती श्वेतवती याज्यानुवाक्ये श्वेतवती इति श्वेतावती याज्यानुवाक्ये भवतः याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः सतेजस्त्वाय हिरण्यगर्भः सतेजस्त्वायेति सतेजः त्वाय हिरण्यगर्भः सम् हिरण्यगर्भ इति हिरण्यगर्भः समवर्तत अवर्तताग्रे अग्र इति इत्याघारम् आघारमित्याघारम् आघारयति घारयति प्रजापतिः प्रजापतिर्वै प्रजापतिरिति प्रजापतिः वै हिरण्यगर्भः हिरण्यगर्भः प्रजापतेः हिरण्यगर्भ इति हिरण्यगर्भः प्रजापतेरनुरूपत्वाय प्रजापतेरिति प्रजापतेः अनुरूपत्वाय सर्वाणि अनुरूपत्वायेत्यनुरूपत्वाय सर्वाणि वै वा एषः एष रूपाणि रूपाणि पशूनां प्रति प्रत्या आरभ्यते लभ्यते यत् यच्छ्मश्रुणः श्मश्रुणस्तद् तत्पुरुषाणां रूपं यत् यत्तु परः तु परस्तद् तदश्वानाम् अश्वानां यद् यदन्यतो दन्तद् अन्यतो दन्नित्यन्यतः दन् तद्गवां यत् यदव्याः अव्या इव शफास्तद् तदवीराम् अवीरां यद् यदजः अजस्तद् तदजानाम् अजानाम् वायुः वायुर्वै वै पशूनाम् प्रियम् धाम यद् यद्वायव्यः वायव्यो भवति भवत्येतम् एतमेव एवैनम् अभिसञ्जानानाः सञ्जानानाः पशवः सञ्जानाना इति सञ्जानानाः पशव उपतिष्ठन्ते तिष्ठन्ते वायव्यः कार्याः प्राजापत्या इति प्राजापत्या इत्याहुः आहुर्यद् यद्वायव्यम् कुर्यात् प्रजापतेरिति प्रजापतेः याद्यत् प्राजापत्यम् कुर्यात् प्राजापत्यमिति प्राजापत्यम् कुर्याद्वायोः वायोर्याद् यद्वायव्यः पशुः पशुर्भवति तेन वायोः
वायोर्न नैति एति यत् यत्प्राजापत्यः प्राजापत्यः पुरोडाशः प्राजापत्य इति प्राजापत्यः पुरोडाशो भवति भवति तेन तेन प्रजापतेः प्रजापतेर्न प्रजापतेरिति प्रजापतेः नैति एति यत् यद्वादशकपालः द्वादशकपालस्तेन द्वादशकपाल इति द्वादशकपालः तेन वैश्वानरात् वैश्वानरान्न नैति एत्याज्ञा वैष्णवम् आज्ञा वैष्णवमेकादशकपालम् आज्ञा वैष्णवमित्याज्ञा वैष्णवम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्भवति भवति दीक्षिष्यमाणः दीक्षिष्यमाणोऽग्निः अग्निः सर्वाः सर्वा देवताः देवता विष्णुः विष्णुर्यज्ञः यज्ञो देवताः देवताश्च चैव एव यज्ञम् यज्ञम् च आरभते रभतेऽग्निः अग्निरवमः अवमो देवतानाम् देवतानाम् विष्णुः विष्णुः परमः परमो यत् यदाज्ञा वैष्णवम् आज्ञा वैष्णवमेकादशकपालम् आज्ञा वैष्णवमित्याज्ञा वैष्णवम् एकादशकपालम् निर्वपति एकादशकपालमित्येकादशकपालम् निर्वपति देवताः निर्वपतीति वपति देवता एव श्रीकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। गोविन्द